दशमस्कन्धः अथ चतुःपञ्चाशत्तमोऽध्यायः 54th chapter श्रीशुक उवाच इति सर्वे सुसंरब्धा वाहनारोग्यदूषिताः स्वे स्वे बलैः परिक्रान्तान् वियुगोदितकार्मुकाः तानापतदालोक्य यादवानीकयूतपाः तस्तुः तत्सम्मुखा राजन् विस्फूज्य स्वधनुं शीते अश्वपृष्ठे गजस्कन्धे रथोपस्थे च कोविदाः मुमुजुः शरवर्षाणि मेघाद्रिष्पपो यथा पत्युर्बलं शरासारैः चन्नं वीक्षतु मध्यमा सव्रीडमैक्षत्तत्वक्त्रं भयविह्वललोचना प्रहस्य भगवानाहमास्पबहिर्वामलोचने विनक्ष्यति अधुनैव तावकेशात्रवं बलं तेषां विक्रमं वीरा गजसङ्कर्षणादयः अमृष्यमाना नाराचैः जग्नुर्हयगजान् रथान् पेतुशिरां सरथिनामश्विनां गजिनां भुवि सकुण्डलगिड्डानि शोष्टीशानि च कोटिजः हस्ताचारिकदेश्वासाः करभा ऊर्वोऽङ्ग्रयः अश्वाश्वतरणागोष्ठ करमर्त्यशिरांसि च हन्यमानबलानीका वृष्टिभिः जयकाङ्क्षिभिः राजा जग्मुः जरासन्धपुरःसराः शिशुपालं समभ्येत्य कृतदारनिवातुरं नष्टत्विषं गतोत्साहं शुष्यद्वदनमब्रुवन् भो पुरुषशार्दूल दौर्बलस्यमिदं त्यज न प्रिया प्रियो राजन् निष्ठादेषु दृश्यते यथा दारुमयीयोषिन् नृत्यते कुहकेचयः एवं निष्परतन्त्रोऽयं निगते सुखदुःखयोगो शौर्ये सप्तदशाहं वै संयुगानि पराजितः त्रयोर्विंशतिभिः सैन्यैः जिद्य एकमहं परं तत्राप्यहं न शोचामि न प्रहृष्यामि कर्गिचित् कालयुक्तेन जान् विद्रावितं जगत् अधुनापि सर्वे वीरयूतपयूतपाः पराजिता बल्कुतन्त्रैः यदुभिः कृष्टपालितैः विपवो जिग्गुरधुना काल आत्मानुसारिणे तदा वयं विजिष्यामो यदा कालः प्रदक्षिणः एवं प्रबोधितो मित्रैः चैत्योगात् सानुगः पुरं हतशेषा पुनस्तेऽपि स्वं स्वं पुरं नृपाः रुक्पीतु राक्षस्योद्वाहं कृष्टद्वित् असहन् स्वसु पृष्ठतोगमत्कृष्टम् अक्षौहिण्यावृतो बली रुक्म्यामश्य सुसंरब्धः शृण्वतां सर्वभूजः प्रतिजज्ञे महाबाहुभूतं शिरः सशरासनः हत्वा समरे कृष्णम् अप्रत्यूह्य च रुक्मिणी कुण्डितं न प्रविक्ष्यामि सत्यमेतद्ब्रवीमि वः इत्युक्त्वा रथमारुह्य सारथि प्राहसत्परः चोदयाश्वान् यतः कृष्टः तस्य मे संयुगं भवेत् अद्याहं निशितैर्बाणैः गोपालस्य सुदुन्मतेः नेष्ये वीरेण सुसामे प्रसवं हृता विकत्तमानः कुमतिः ईश्वरस्याब्रवीत् रथेनैकेन गोविन्दं तिष्ठतिष्ठेति यदाह्वयत् धनुर्विकृष्य सुदृढं जग्ने कृष्टं त्रिभिः शरैः आवजाद्रक्षणं तिष्ठैदूनां कुलपांसनः कुत्र यासि स्पृशारण्ये मुषित्वाद्वांशवद्भिः हरिष्येदमदं मन्दमायिनः कूटयोधिनः यावन्न मे हतो बाणैः शयिता मुञ्जदारिकां स्वयं कृष्टो धनुश्चित्वा षड्भिर्विव्याधरुक्मिणम् अष्टभिः चतुर्वाहानि द्वाभ्यां सूतं द्विजं त्रिभिः स चान्यद्धनुरादाय कृष्णं विव्याध पञ्चभिः तैस्ताडितशरैर्घ्रीस्तु चिच्छेदधनुरच्युतः पुनरन्युपादित्य तदपि यच्चिनदव्ययः परिकम्पट्टिशं शूलं चर्मासि शक्तितोमलौ यद्यदायुधमादत्त तत्सर्वं सोचिनद्धरिः ततो रथादवप्लुत्य खड्गपाणिर्जिगांसया कृष्णमभ्युद्रवत्कुद्धः पतङ्गैव पावकम् तस्य चापखड्गं तिलशः जन्मचेषुभिः चित्वासि माददे तिक्वं रुक्मिणं मन्तुमुद्यतः दृष्ट्वा भ्रातृवधोद्योगं रुक्मिणी भयविह्वला पतित्वा पादयोः उवाच करुणं सति योगेश्वर प्रवीणात्मन् देव जगत्पदे हन्तुं नार्हसि कल्याण भ्रातरं मे महापूजा श्रीशुक उवाच तया परित्रासविकम्पिताङ्गया तुषावशुष्यन् मुखरुद्धकण्ठया कातर्या विस्रंसित हेममालया गृहीतपादः करुणोऽन्यवर्तत शैलेन तमसाधुकारिणं स्पश्रुकेशं प्रवपन् गरूपयत् तावन्ममर्दुः परसैन्यमद्भुतं यदुप्रवीर नलिनीं यथा गजाः
कृष्णादिकमुपव्रज्य ददृशुः तत्र रुक्मिणम् तथा भूतं हतप्रायम् दृष्ट्वा संकर्षणो विभुः विमुच्य बद्धं करुणः भगवान् कृष्णमब्रवीत् असौ द्विधं त्वया कृष्ण कृतं स्मज्जुगुप्सितं वपनं स्वश्रुकेशानां वैरूप्यं सुहृदो वदः मयिवास्मान् साध्वयुसूयेता भ्रातुर्वैरूप्य चिन्तया सुखदुःखदो न जान्योऽस्ति यदस्वकृत भुक्पुवान् बन्धुः वदार्हदोषोऽपि न मन्दोहो वदमर्हति त्याजस्वेनैव दोषेण हतः किं मन्यते पुनः क्षत्रियानामयं धर्मः प्रजापतिविनन्वितः भ्राता भ्रातरं हन्यात् हेन घोरतरस्ततः राजस्य त्रियोमानस्य तेजसः मानिनोऽन्यस्य वा हेतोः श्रीमदान्ताः क्षिपन्ति तवेयं विषमा बुद्धिः सर्वभूतेषु दुर्हृदा यन्मन्यसे तदा भद्रं सुहृदा भद्रमग्यवत् आत्ममोहो नृणामीश कल्प्यते देवमायिनः सुहृद् दुर्हृद् उदासीन इति देहात्ममानिना एक एव परो ह्यात्मा सर्वेषामपि देहिनां नानेन गृह्यते मूढैः यथा ज्योतिर्यथा नभः देह आदित्यमानिश द्रव्यप्राणगुणात्मकः आत्मनीय विद्यया क्षिप्तः संसारयति देहिनं नात्मनोऽन्येन संयोगो योगश्च सदस्वति तद्धेतुत्वात् तत्प्रसिद्धेः दृग्रूपाभ्यां यथा रवेः जन्मादयस्तु देहस्य विक्रियानात्मनः क्वचित् कलानात्मदे नैवेन्दोः मृतिर्यस्य कुहूरिव यथा शयान आत्मानं विषयान् फलमेव च अनुक्तेऽपि अपत्यर्थे तदाप्नोति अबुधो भवम् तस्मात् शोकम् आत्मशोकविमोहनम् तत्त्वज्ञानेन निर्हृत्य स्वस्था भव शुचिस्मिते श्रीशुको उवाच एवं भगवतः रामेण प्रतिबोधिता वैमनस्यं परित्यज्य मनोबुद्ध्या समादने प्राणावशेष उत्सृष्ट्वा विद्विहि दिग्विहितबलप्रभः स्मरन् निरूपगतं विदधात्ममनोरथः चक्रे भोजकटं नाम निवासाय महत्पुरम् अहत्वा दुर्मतिं कृष्णम् अप्रत्यूह्यवीयसि कुण्डिनं न प्रवेक्ष्यामि इत्युक्त्वा तत्रावसदृशा भगवान् भीष्मकुसुताम् एवं निर्जित्य भूमिपान् पुरमानीय विधिवत् उपयेमे कुरुद्वः भगवान् भीष्मकुसुताम् एवं निर्जित्य भूमिपान् पुरमानीय विधिवत् उपयेमे कुरुद्वः रुक्मिणी वैभोग वैभोग रुक्मिणी कृष्ण कल्याण वैभोग कृष्ण भगवान की जय तदा महोत्सव नृण यदुपुर्यां गृहे अभूदरण्य भावानां कृष्णे यदुपते नृप नराश्च मुदिताः प्रदृष्टमणिकुण्डला पारिबर्हमुपाजग्मुः वरयो चित्रवाससोः सा वृष्टिपुर्युक्तभिदेन्द्रकेतुभिः विचित्रमाल्याम्बररक्ततोरणे भवो प्रतिद्वार्युपकृतमङ्गलैः आपूर्णकुम्भा गुरुधूपदीपकैः तिक्तमार्गपदच्युद्भिः आहूत प्रेष्ट भूभुजा गजैः उद्वासुपरामृष्ट रम्बापु गोपशोभिता कुरु सृञ्जय कैकेय विदर्भयदु कुन्तयः
वितो मुदिरे तस्मिन् सम्भ्रमात् परिधावता रुक्मिण्या हरणं श्रुत्वा गीयमानं ततस्ततः राजानो राजकन्याश्च बभूवुः वृषविस्मिताः द्वारकायाम् अभूत् राजन् महामोदः पुरौकसा रुक्मिण्या रमयोपेतं दृष्ट्वा कृष्णं श्रियपतिम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे रुक्मिणी उद्वाहे चतुःपञ्चाशत्तमोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। रुक्मिणी कृष्ण भगवान की जय। प्रेम केंद्र सद्गुरुनाथ महाराज की जय। द्वारका धाम की जय।